खिलवेदनीडाधिरूढं द्विषत्पीडनोत्कण्ठिताकुण्टवैकुण्ठपीठी कृता स्कन्दमीडे स्वनीडा गतिप्रीतरुद्रा सुकीर्तिस्तनाभोगाढोपगूढं स्फुरत्कण्टका यदा विपमानद्विजिह्वाधिपा कल्पविष्पर्यवाणस्पटावाटिका रत्नरोचिश्चटाराजिनी कान्तिकल्लोलिनीराजितं कान्तिकल्लोलिनीराजितम् जयगरुडसुपर्णदर्वीकराः तिक्षिप्तदम्भोलिधाराकिना कल्पकल्पान्तवातूलकल्पोदयानल्पा दैत्यारि दैत्यारिजैत्रध्वजारोह निर्धारितोत्कर्ष सङ्कर्षणात्मन् गरुत्मन्मरु पञ्चकाधीशत्यादिमूर्ते न कश्चित् समस्ते नमस्ते पुनस्ते नमः पर्याय निर्याता पक्षा निलास्पालनोद्वेलपादोऽ चपेटाहता ये चण्डतुण्डाय नृत्यद्भुजङ्गब्रुवेज्रिणे संस्त्रया तु व्यमध्यात्मविद्याविधेया विधेया भवद्धाश्च मा पादयेथा दयेथाश्च मे मनुरनुगतपक्षिवक्त्र स्फुरतारकस्तावकश्चित्रभानुप्रिया सीकरस्त्रायतां न स्त्रिवर्गापवर्गप्रसूतिः परव्योमधामन्वलत्वेषि दर्पज्वलत्वालकिन्या प्रतिज्ञावतीर्न स्थिरां तत्त्वबुद्धिं परां भक्ति जगन्मूलकन्दे मुकुन्दे महानन्ददोगत्रीं दधिधामुदा का महीना महीना महीनान्तका षट्रिं नवीन नरपरिपाटी नवीनगुम्भगणः विष्णुरदण्डकोऽयं विघटयतु विपक्षवाहिनी व्यूहम् विचित्रसिद्धितः वेंकटेशविपस्चिता वेङ्कटेशविपश्चिता शाय गीतो सिम्हाय कवितार्किकसिंहाय गुनसालिने श्रीमते वेङ्कट य नमः इति श्रीगरुडदण्डकं सम्पूर्णम्